निर्गच्छामि। हीत्रोतः होरात्रयस्य अनन्तरं मम विमानयानम् अस्ति मुम्बैनगरं प्रति। श्वः इत्युक्ते भारतदेशे मार्च् मासस्य प्रथमे दिनाङ्के प्राप्स्यामि। इदानीं हीत्रो स्थानं प्रति गच्छन् अस्मि। विमानम् इदानीम् अवतरति। विमानयान उपरितः कानिचन चित्राणि। वातायनस्य पार्श्वे एव उपविशन् अस्मि। सर्वं स्पष्टमस्ति। इदानीं विमानम् अवतरति। 15 निमेषस्य अनन्तरम् अहं लण्डन् हीत्रो इति विमानस्थानं प्रति प्राप्स्यामि। लण्डन् हीत्रो विमानस्थानं टर्मिनल् मध्ये आगतवान् अस्मि अहं। विमानयानस्य ल्याण्डिङ्ग् अनन्तरं 1 hour 5 minutes इत्युक्ते 4 निमेषाधिक 1 होरा अनन्तरमेव ल्याडर् तदनन्तरं कोच् सर्वम् आगत्य विमानतः जनाः बहिः आगतवन्तः। एतादृशं शोचनीय अवस्था अस्ति पाश्चात्येषु राज्येषु। इत्युक्ते अत्र जनाः न्यूनाः एव। अतः अत्र तु कष्टावस्था एव। भारतदेशे तु झटिति एव सर्वम् आगत्य जनाः विमानतः निर्गच्छन्ति, किन्तु अत्र तु 1 होरा अभवत्। 1 होरा 4 निमेषं 1 hour 4 minutes। तदनन्तरमेव अत्र सर्वं व्यवस्थां ते कृतवन्तः। एतादृशं शौच्यावस्था अस्ति पाश्चात्यराज्येषु। तत्र तु जनसङ्ख्या अपि न्यूनम् इदानीं भवति एव। अतः एतादृशं कष्टावस्था अस्ति इति जनाः बहिः न वदन्ति एव, किन्तु एतादृशी एव अवस्था अत्र इदानीं। मम विमानयानं तु मुम्बै 425 B135 टर्मिनल् 5 तः। अतः अहं फ्लैट् कनेक्षन्स् टर्मिनल् 245 फ्लैट् कनेक्षन्स् 3 इति लिखितम्। अत्र 245 मध्ये गच्छन् अस्मि। सम्यक् सुविधा अस्ति एव। इत्युक्ते सोपानानि सन्ति, उन्नयनी अस्ति, एस्केलेटर् अस्ति, लिफ्ट् अस्ति, सर्वमस्ति एव अत्र। अत्र व्यवस्थाः सर्वं सम्यक् एव। अहम् उन्नयनी न उपयोगं करिष्यामि इति चिन्तयित्वा सोपानानि उपयुज्य अधः गच्छन् अस्मि। अत्र टर्मिनल् कनेक्षन्स् फॉर फ्लैट 5 इति अत्र इदानीं रेल् यानम् आगच्छति।
रेल् यानम् उपयुज्य अहं ट्रेन् टर्मिनल् 5 गच्छामि. मम तु टर्मिनल् 5 एव, अतः टर्मिनल् 5 तु कुत्र इति अहं पश्यामि. टर्मिनल् 5 कृते अत्र तिष्ठव्यम् इति लिखितमस्ति. अतः अत्र इदानीम् अहं अत्र ब्रिटिश् एर्वेस् तेषां बहूनि विमानानि सन्ति एव. अहम् इदानीं बस् यानेन एव आगतवान्. अत्र यत्र अहं निर्गतवान् ततः कोच् आसीत्. कोच् उपयुज्य कोच् मार्गेण एव अत्र टर्मिनल् 5 स्थानं प्रति आगतवान्. टर्मिनल् 5 मध्ये अस्ति मम द्वितीयविमानयानमस्ति. BA135 इति अहं चिन्तयामि. 25:04 सायङ्काले इतः निर्गच्छति. अतः टर्मिनल् 5 इति स्थानं प्रति आगतवान्. अत्र विशेषव्यवस्था भवति एव. ब्रिटिश् एर्वेस् तेषां लाञ्ज् अस्ति. इत्युक्ते तत्र सुखासन्दाः सर्वं भवन्ति एव. तत्र किञ्चित् विश्रामं स्वीकृत्य किञ्चित् अहं चिन्तयामि विश्रामं स्वीकृत्य अहं तत्र स्नानमपि करिष्यामि इति चिन्तयामि. अत्र बहवः आपणाः सन्ति मार्गमध्ये. एतादृशं सम्यक् व्यवस्था तु अस्ति एव अत्र. किन्तु अहं पूर्वमेव उक्तवान्, जनाः न्यूनमेव. इत्युक्ते to do low-level work like driver, coaches, moving, shifting, ladder, etc. There are lesser number of people. That's the problem. That's the problem with most Western nations because of declining population, and also for these kind of jobs which are lowly paid, people are reluctant to come forward to these kind of jobs. So I am now going to Terminal 5, which is where my next flight to Mumbai is. अत्र तु फास्ट ट्रैक मार्गे अहम् आगतवान्. ये जनाः बिस्नेस् क्लास् मध्ये तेषाम् आरक्षणम् अस्ति, तेषां तु फास्ट ट्रैक मध्ये अत्र सुविधा भवति. तत्रापि पश्यतु, फास्ट ट्रैक मध्ये अपि कियत् सम्मर्दः अस्ति इति. एतादृशम् अवस्था अस्ति अत्र.